आशुतोष शशांक शेखर चंद्रमौलि चिदंबरा कोटि कोटि प्रणाम शंभु कोटि नमन दिगंबरा। निर्विकारोंकार विनाशी तुम्ही देवाधिदेव जगत सर्जक प्रलय करता शिवं सत्यं सुंदरा। गतपः पुनन्दो विश्वमोहिनी प्रभवन्ति देवी रुदिताभ्यः सुचिरा पूत एमि दीक्षा तपसोस्तनूरसितान्त्व शिवाकुसगमनं परिदते भद्रं भद्रं पुख्यन्न ॐ ईशानाय नमः। अतः पूर्ववक्त्रध्यानमो Shravan Masam, we are here in Pashupatinath temple to do Ekadasa Rudra Parayanam in Shankar Mutt, and then we go into the main mandir and do the Abhishekam. It's a paid Abhishekam. Bayam Ukano Jata Vedasa Masat Prede Rakshita Payodadabha Swastai Swastina Indro Vradasava Swastina Pukha Visvaveda स्वस्ति नस्ताक्षो अरिष्टानेमि स्वस्ति नो बृहस्पतिर्दधातु प्रखरसो वामरुतः विस्मिमातरः शुभं जावानो विदते कुजगमयः अग्निजिह्वामनवः सूरचक्षसो विश्वेनो देवा अवस गमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम चविर्जत्राः स्थिरैरङ्गैस्तुष्टुवा कुशस्तनो विव्यसेमहिते वहितं जदायुः शतमेन्न शरदो अन्ति देवा जत्रा न सकाचरसन्तनो नाम पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिकता युर्गन्तोः आदित्यन्तरिक्षमदितिर्माता स पिता स पुत्रः अदितिः पञ्चधनामदितर्जातमदितर्जनित्वं योः शान्तिरन्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तर्विश्वेन्द्रः समाश्रितः मूले पश्यतु ब्रह्मा मध्ये मातृगणाः स्मृताः वृक्षौ तु सागरः सप्त सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदोऽप्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशं समाश्रिताः तत् प्रार्थना ॐ देवदानव संवादे मध्यमाने महोदधो उत्पन्नो चितदा कुम्भ विधृतो विश्वना स्वयं त्वत्त्वयि सर्वतीर्थानि देवा सर्वे त्वयि स्थिता त्वयि तिष्ठन्ति भूतानि त्वयि प्राणः प्रतिष्ठितः शिवः स्वयं त्वमेवासि विष्णुस्त्वं च प्रजापतिः आदित्या वसवो रुद्रा विश्वे देवाः सपैतृकाः त्वयि तिष्ठन्ति सर्वेऽपि यतः कामफलप्रदा तत्प्रसादादिनं यज्ञं कर्तुमीहे चलुद्भव कुरु देवी सा प्रसन्नो भव सर्वदा। ओम तथा कलशस्कंदप्रदेशी ओम गणपत्यादि पंचादनेभ्यो नमः ओम विनायकादि पंचलोकपालेभ्यो नमः ओम सूर्यादि नवग्रहेभ्यो नमः ओम ईश्वरादिदेवेभ्यो नमः ओम अग्न्यादि प्रतिथिदेवेभ्यो नमः ओम इंद्रादि दशदिक्पालेभ्यो नमः ओम ध्रुवाद्यष्टवसुभ्यो नमः ओम दात्रादि द्वादशादित्येभ्यो नमः ओम वीरभद्रादि एकादशरुद्रेभ्यो नमः ओम गौर्यादि षोडशनाथेभ्यो नमः ओम आवाहारी सप्तमर्भ्यो नमः ओम विनायकाय नमः ओम ब्रह्मणे नमः ओम रुद्राय नमः ओम विष्णवे नमः ओम अर्काय नमः ओम वनस्पतिभ्यो नमः ओम सूर्यः सौर्यमथेन्द्रेन्द्रपदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुः गुरुतां शुक्रः सुखं संसनिः राहुर्बाहुबलं करोतु सततं हेतुः कुलस्योन्नतिम्
नित्यं प्रीतिकरा भवन्तु मम ते सर्वेऽनुकूलाः आयुष्सवित्तं च तथा सुखं च धर्मतलावौ बहुपुत्रतां च सत्तुक्षयं राजसुपूज्यतां च तुष्टग्रहक्षेमकरा भवन्तु ॐ सूर्यादिनवग्रहेभ्यो नमो नमः देवमः असि महन्नादेवानामसुज्य पुरोहितो विभुज्योतिरदाभ्यं सायन्त इव सूर्यं विश्वेदिन्द्रश्रवक्षत वशूनि जाते जनमान ओजसा प्रतिभा अद्या देवा उदिता सूर्यशनिरगुंहसः पिप्रिता निरवद्यात्ता तन्नो मित्रो वरुणो मा महान्ता सिन्धु पृथिवी उत द्यौः कृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् रथेन देवो जयेभ्यो विश्वरूपेभ्यः सबो नमो नमः सेनानीभ्यः सबो नमो नमो रथेभ्यो रथेभ्यः सबो नमो नमः क्षत्रिभ्यः सङ्ग्रहेभ्यः सबो नमो नमो महाभ्यो अर्वकेभ्यः सबो नमो नमः तक्षभ्यो रथकारेभ्यः सबो नमो नमः कुलालेभ्यः पुञ्जिष्ठेभ्यः नमो नमः श्वनिभ्यो मृगैरः नमो नमः श्वाभ्यः श्वपतिभ्यः नमो नमो भवाय च रुद्राय च नमः हर्पाय च पशुपतये च नमो नीलक्रिये नमः प्रवृत्तिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीलिष्टमाय च कुमते च नमो ह्रस्वाय बृहते च परिमेयसे च नमो वृद्धाय च सवृते च नमोग्राय च Bhagmati river in Pashupatinath temple. After darshan, they asked to see a few things. It's the Bhagmati river in Pashupatinath temple. Guhyeshwari temple, this is a Shakti Peeth where Devi's Guhya Bhagam fell. When we came in 2016, we were able to go inside and touch it. Now from top we just see somebody had a special recommendation and they were doing feeding for the baby, like another Annaprashanam for the first time. So only they were down. You just see from top, and the priest, lady priest, does Charan Sparsh and puts water, not Charan Sparsh, but Jal Sparsh, she puts water from there. That's the only thing we could get. We saw the colors and the dome that covers the Guhya Bhagam kind of thing for Devi. That's it for this darshan.